नित्यं शुचिद्धानन्दरूपिणी। अद्य समापनी सभायां उपस्थितेभ्यः महापुरुषेभ्यः चरणकमलयोः तथा च उपस्थितेभ्यः भक्तवृन्देभ्यः ब्रह्मचारिवृन्देभ्यः मातृभ्यश्च अहं सर्वेषां चरणेषु प्रणामं ज्ञापयामि। अस्माकं जीवने संस्कृतस्य आवश्यकता अस्ति, अतः वयं संस्कृतस्य व्यवहारं कुर्मः। एते महापुरुषाः अनेका विषयाः अत्र प्रकाशयन्ति। कथं वयं संस्कृतस्य प्रचारं प्रसारं च करिष्यामः। अहमपि किञ्चित् वक्तुं प्रयासं करिष्यामि, किन्तु एतस्य पूर्वे अहम् एकं वाक्यं वदिष्यामि, एकं विषयं वदिष्यामि। अत्र आगत्य सर्वे वदन्ति रामात्मानन्द अत्र शिक्षकः शिक्षां ददाति। श्रीमद् महाराज जी अत्र आगत्य वदति कि रामात्मानन्द महोदय महाराजः शिक्षकः अस्ति, किन्तु एतत् नास्ति, एतत् सत्यं रूपेण नास्ति। वयं यदि पश्यामः रङ्गमञ्चे यदा पाञ्चालिका नृत्यं करोति, पुतुल पाञ्चालिका अर्थस्य अर्थः किं? पुतुल। पाञ्चालिका यदा रङ्गमञ्चे नृत्यं करोति तस्य पृष्ठे एकः सूत्रधारः भवति। सूत्रधारेण विना कदापि पाञ्चालिका नृत्यं कर्तुं न शक्नोति। तथैव अहम् अत्र आगत्य यत् किमपि पाठयामि तत् मम शक्तिः नास्ति। अहम् अत्र आगत्य पाठयामि, भवत्यः आगत्य अत्र मां पाठनं ददाति, प्रत्यः पाठनं भवति, सुन्दर कथा भवति, अहं वदामि, अन्ते सर्वे वदन्ति हस्तं ताडनं करोति, सर्वे वदन्ति रामात्मानन्ददेव सम्यक् जानन्ति। अस्तु, नास्ति। मम पृष्ठे एकः सूत्रः अस्ति, यस्य सूत्रधारः भवति मम गुरुदेवः। तस्य हस्ते सूत्र अस्ति, स यदा नृत्यं कारयति अहं तथा नृत्यं करोमि। एतस्मिन् विषये मम पुत्रः अस्ति, मम किमस्ति? भवन्तः अत्र वदन्ति कि श्री रामात्मानन्ददेवः सम्यक् पाठयति, नास्ति। गुरुदेवस्य कृपा अस्ति, गुरुदेवस्य हस्ते सूत्रः अस्ति, अतः यथा नृत्यं कारयति अहं तथैव करोमि। एतस्मिन् विषये मम किमपि प्रशंसानीययोग्य किमपि विषयः नास्ति। भवन्तः एकः विषयं पश्यतु, कियत् दिन पूर्वे गुरुदेवः एकस्मिन् दिवसे अत्र न आसीत्, सभा शिबिरे न आसीत्, किन्तु शिबिरे यस्मिन् दिने गुरुदेवः न आसीत् तस्मिन् दिने वयं किमपि आनन्दं न प्राप्तवन्तः। अहं वदामि स्म, अहं किमपि वक्तुं न शक्नोमि, मम मनसि किमपि वाक्यं न आगच्छति। वर्तमान् आसम्, गुरुदेवः तदा अत्र उपस्थितः नास्ति, अतः पाञ्चालिकायाः सूत्रधारः नास्ति, पाञ्चालिका कथं नृत्यं करिष्यन्ति? एतादृश गुरुदेवः नासीत्, अतः अहं किमपि कर्तुं तदा तस्मिन् दिने न शक्नोमि। गुरुदेवः वदति एकदिनाङ्कतः 10 दिनाङ्कपर्यन्तं चलिष्यति, अहं चिन्तयामि अहं कथं करिष्यामि, गुरुदेवः अत्र न भविष्यति। किन्तु अहं चिन्तयामि न, गुरुदेवस्य द्वयः शक्तिः अस्ति, साकाररूपे गुरुदेवः भवति, निराकाररूपे अपि गुरुदेवः भवति। निराकाररूपे यदा आत्मारूपे भवति, आत्मा तु सर्वत्र अस्ति, गुरुदेवः अत्र भविष्यति। अतः एतस्य विषयस्य उपरि अहं ध्यानं दत्त्वा पाठयिष्यामः। यदि भवन्तः मनसि यदि संस्कृतस्य विषयस्य उपरि यदि प्रेमः अस्ति, यदि पठितुम् इच्छन्ति
यदि वक्तुम् इच्छन्ति अत्र आगत्य किमपि सर्वेषां कृते वक्तुं प्रयासं करिष्यन्ति इत्यादि यदि भावः मनसि अस्ति तस्य भावस्य प्रयत्नं करणीयम् एकदिनाङ्कतः 10 दिनाङ्कपर्यन्तम् अतः अत्र पुनः चलिष्यति भवत्यः पुनः अत्र आगच्छन्तु अहं पाठयितुं प्रयत्नं करिष्यामि अहं पाठयितुं शक्नोमि एतत् अहं न वदिष्यामि पाठयितुं प्रयत्नं करिष्यामि अस्तु एतदस्ति विषयः गच्छति इदानीम् अहं किञ्चित् संस्कृतस्य विषये वदिष्यामः यदि गुरुदेवस्य सूत्रं चलिष्यति गुरुदेव यदि सूत्रं किमपि करिष्यति तर्हि मुखे आगमिष्यति अतः वयं भारतीयाः अस्माकं जीवने संस्कृतस्य आवश्यकता अस्ति पूर्वे यदि वयं पूर्वेस्मिन् काले पुराकाले ऋषीणां काले वयं द्रष्टुं शक्नुमः तदा या भाषा आसीत् सा संस्कृतेन आसीत् सर्वे वदन्ति संस्कृतभाषा देवानां भाषा किन्तु अहं वदामि संस्कृतभाषा न तु देवानां भाषा मनुष्याणां भाषा देवानां भाषा सर्वासां भाषा संस्कृतभाषा एतस्य प्रमाणमस्ति अहम् एतदेव न वदामि एवं न वदामि एतस्य प्रमाणमस्ति प्रमाणं किं वयं द्वापरयुगे पश्यामः एतत् कलियुगः अस्ति द्वापरयुगे यदा भगवान् श्रीकृष्णः गीता वदति कुत्र वदति महाभारते युद्धे वदति युद्धस्य कथा किन्तु वदति किम् आत्मनः कथा तो युद्धं यदा कर्तुं वयं गच्छामः तर्हि मनसि कोपः भवति बहु किञ्चित् भवति तर्हि तस्मिन् दिने यदि बाङ्ग्लाभाषा भवति हिन्दीभाषा भवति तर्हि तदेव भाषया भगवान् वक्तुं शक्नोति किन्तु भगवान् बाङ्ग्लाभाषायां न वदति भगवान् हिन्दीभाषायां न वदति भगवान् संस्कृतभाषायां वदति सर्वे जनाः संस्कृतभाषा बोधयति अतः भगवान् वदति कोऽपि न बोधयिष्यति भगवान् किमर्थं वदिष्यति तस्मिन् दिने सः न वदिष्यति तो अस्माकं संस्कृतभाषायाः कुटारप्रः आङ्ग्लभाषया कृतः अस्माकं देशे भारतीयदेशे संस्कृतभाषायाः प्रचारम् अधिकः आसीत् भारतस्य संस्कृतिः आसीत् तद् एव दृष्ट्वा आङ्ग्लजनाः चिन्तयन्ति भारतस्य नाशः करणीयः ते एकः वदति भारतीयस्य नाशः करणीयः चेत् भारतीयस्य संस्कृतिः नष्टा करणीया यदि कस्यापि देशस्य संस्कृतिः नष्टा भवति तस्य देशस्य नाशः एव भवति तस्य तत्र बोम्ब ब्लास्टिङ्ग् प्रयोजनं नास्ति संस्कृतिः यदा वयं नष्टं करिष्यामः भारतीयानां तर्हि संस्कृतस्य नाशः भवति भारतस्य नाशः भवति तो वयं तत्र गत्वा किं करिष्यामः अधिकारं नेष्यामः तो ते प्रथमं कार्यं कुर्वन्ति संस्कृतभाषा कठिना भाषा मृता भाषा च कुर्वन्ति वयं पश्यामः किमपि मिथ्याभाषणं यदि बारं वदिष्यामः 112 अधिक यदि वदिष्यामः तर्हि अस्माकं मनसि यत् सत्यं नास्ति तत् सत्यम् इव प्रतीयते यत् सत्यं नास्ति तत् सत्यमेव प्रतीयते अतः ते आङ्ग्लजनाः किं कुर्वन्ति तत्र गत्वा वै संस्कृतभाषा कठिना भाषा संस्कृतभाषा मितभाषा कोऽपि न वदति कोऽपि न बोधयति एतत् कृत्वा ते किं करोति सर्वेषां मनसि एकः संस्कारः ददाति किं संस्कृतभाषा कठिना भाषा अतः कोऽपि प्रयासं न कुर्वन्ति अतः कोऽपि संस्कृतभाषया वक्तुं न अपि इच्छन्ति तदा ते किं द्वितीयकार्यं किं कुर्वन्ति ते आगत्य अत्र एकं आङ्ग्लभाषायाः विषयं विद्यालये एकं विषयं स्थापयति वै आङ्ग्लभाषा पठनीया
यदि आङ्ग्लभाषा यदि भवन्तः पठिष्यन्ति तर्हि वयं भवन्तं दास्यामि, किं दास्यामि, चाकुरी दास्यामि इत्यादि इत्यादि दास्यामि। ते किं कुर्वन्ति, लोभेन ते एतद् ग्रहणं करोति। आङ्ग्लभाषायाः प्रवेशं कुत्र भवति, विद्यालये भवति। अनन्तरं किं कुर्वन्ति, ते सेपरेट् करोति, सर्वे अलगा पार्थक्य करोति, पृथक् करोति, पृथक् इंगिलिभाषायाम् आङ्ग्लभाषायाः विद्यालयं रचयति। तत्र ते विभिन्नानि वस्तूनि आनीत्वा प्रदर्शयति। वै पश्यतु कीदृशं सुन्दरं सुन्दरं वस्तु अस्ति, आगच्छन्तु वयं माडर्न् शिक्षां दास्यामः, आगच्छतु। इदानीं किमपि संस्कृते कोऽपि न वदति, संस्कृतस्य कुत्रापि कार्यं नास्ति। तो वयं भवान् संस्कृतरीत्या किं करिष्यन्ति, किमपि कार्यं न मनिष्यति। यदि भवान् आङ्ग्ली जानाति, कुत्रापि गत्वा भवान् ददातु, किमपि ते प्रश्नं कुर्वन्ति आङ्ग्लभाषायां, ते यदा उत्तरं दास्यन्ति तदा तस्य चाकरी भविष्यति। अतः संस्कृतस्य पृष्ठे कोऽपि न धावति, सर्वे जनाः आङ्ग्लभाषया प्रति धावति। एतस्मात् कारणात् अस्माकं संस्कृतस्य एतावत् दुरावस्था। गुरुदेवः किञ्चित् पूर्वम् उक्तवान् आसन्, संस्कृते माता रोदिति। पश्यन्तु, माता यदि रोदिति तो पुत्रस्य अपि अभिशापः न आगमिष्यति, पुत्रस्य कदापि किञ्चित् कल्याणं भविष्यति न भविष्यति। अस्माकं किं कर्तव्यं, संस्कृते मातुः मने कथं वयं प्रसन्नता जागरयामः, एतस्य उपरि ध्यानं दातव्यम् अस्ति। एतदस्ति, पश्यतु, अत्र केचन जनाः पाठे न आगतवन्तः, किन्तु ते अत्र उपविष्ट्वा भाषणं श्रुत्वा हस्तताडनं करोति, श्रुत्वा हसति, यदा कदापि यदा कथा वदति तत् श्रुत्वा आनन्दं इत्यादि भावं प्रकटयति। एतस्मिन् विषये किं वदिष्यामि अहं, सर्वे जनाः किञ्चित् बोधयति। कथं बोधयति, वै सः संस्कृतमध्ये PhD न कृतवान्, संस्कृतमध्ये किमपि न पठितवान्, संस्कृतसमयं न आगतवान्, ते अद्य आगत्य कथं बोधयति, एकदिनमपि न भवति। एतस्य एकं सूक्ष्मदृष्टिः अस्ति। अस्माकं शरीरे यत् रक्तं प्रवहति तत् ऋषीणां रक्तः अस्ति, मुनिऋषीणां रक्तः अस्ति। ते जनाः, तेषां रक्ते संस्कृतस्य संस्कारः, शुद्धसंस्कारः आसीत्। अतः तेषां संस्कारः अत्र आगत्य जागृतः भवति। अतः वयं संस्कृते वक्तुं शक्नुमः, वक्तुं बोधयामः। एतस्य एतत् क्षुद्रचिन्तनं मम। अस्तु, अहम् एकमत्र घटना वदिष्यामि मम। वयं चिन्तयामः, वै अहं तु संस्कृतविषये किमपि न जानामि, अत्र आगत्य किं बोधयिष्यामि, भवान् वदति अहं शृणोमि, किमपि न आनन्दं न आगमिष्यति। किन्तु अहं वदामि, अरे संस्कृतभाषा वदनाय व्याकरणं न प्रयोजनं नास्ति। अहम् इदानीं लघुसिद्धान्तमपि न जानामि, अहम् इदानीं काश्यामस्मि, किन्तु इदानीं लघुसिद्धान्तः सम्पूर्णं मम न भवति, किन्तु मम मुखे संस्कृत आगच्छति। कथम् आगच्छति, व्याकरणं प्रयोजनं नास्ति अत्र। अरे यदा लघुबालकः वदति, ते PhD कृतवान् नास्ति, श्रवणसंस्कारः प्रयोजनमस्ति। वयं यदा संस्कृतभारतीं गतवान् आसं, 15 दिवसीय यत् शिबिरं कृतवान्, तत्र स्थित्वा तत्र एका लघुबालिका आसीत्। लघुबालिका तस्य 3 वर्षः भवति। सा किं करोति, संस्कृतभाषया वदति। अरे अहं शृणोमि, वै अहं ज्येष्ठः अस्मि, एषः कनिष्ठः अस्ति, अथवा कथं वदति, मम अग्रे वदति, अहं किमपि वक्तुमपि न शक्नोमि तस्य पुरतः। एकदा अहं चिन्तयामि, अत्र तु कोऽपि नास्ति, अहं तं क्रोडे नीत्वा किञ्चित् किं करिष्यामि, किञ्चित् अभ्यासं करिष्यामि। कोऽपि न पश्यति, किञ्चित् अभ्यासं करोमि। तदा अहम् एकं पुस्तकं नीतवान्, एकदिने अभवत् मम। अहं वदामि, पश्यतु, सा महिला
अहं वदामि सा महिला, अहं तस्यां वदामि का महिला, सा वदति एषा महिला। पश्यतु, अत्र व्याकरणस्य विषयः अस्ति, किन्तु अहं किं वदामि, वै सा महिला, एषा वदति किम्, एषा महिला। तो पश्यन्तु, सः किञ्चित् करोति, किमपि न करोति। इदानीं सः इदानीं जातः, इदानीं तस्य वयसः 3 वत्सरः, कथं वदति वै? यदा सः जन्मं प्राप्नोति तस्मिन् दिनतः तेषां माता पिता किं करोति, श्रवणसंस्कारं ददाति। किमपि वाक्यं तया सह हिंदी भाषायां इंग्लिश भाषायां न वदति, केवलं संस्कृतं वदति। किमपि अपवाक्यं वक्तव्यं तदेव संस्कृतेन वदति, अधूर्तः वदति। तो पश्यन्तु, एतस्य संस्कार, अस्माकं यदि संस्कृतभाषायाः मुखे आनेतव्यं, तो अग्रे अस्माकं संस्कारं प्रयोजनमस्ति। एतत् संस्कारं वयं कुत्र प्राप्नुमः? संस्कृतशिबिरे यदा वयम् आगमिष्यामः, एकमेकं वाक्यं श्रुत्वा पठित्वा लिखित्वा यदा वयं प्रयासं करिष्यामः, अनन्तरं गत्वा वयं किम्, अनन्तरम् अस्माकं मुखे संस्कृतभाषा आगमिष्यति, वयं संस्कृतेन वक्तुं शक्नोमि। इदानीम् अहं वदामि, भवन्तः सन्ति, भवन्तः मनसि आनन्दम् आगच्छति, वै पश्यतु अस्माकम् आश्रमस्य ब्रह्मचारी संस्कृतेन वदति। भवती यदि भवत्याः गृहे वदति, तर्हि बहितः लोकः आगच्छति, भवती पश्यतु एतस्य गृहस्य जनानां मध्ये शुद्धसंस्कारः अस्ति, एते जनाः संस्कृतेन वाक्यं प्रयोगं कुर्वन्ति, तेषां मनसि अपि किं, संस्कृतम् अहं जानामि, एतद् भावः आगमिष्यति। दिल्ली मध्ये केचन जनाः बहितः आगत्य किं ददाति, चायं ददाति, संस्कृतभारती मध्ये चायं ददाति, पत्रिकाम् आनीय ददाति। ते प्रतिदिनम् एकनिमिषस्य कृते आगच्छति, प्रतिदिनं दत्वा गच्छति। ते 2 मासानन्तरं तेषां मुखे संस्कृतम् आगच्छति। कथम् आगच्छति? प्रत्येकदिनम् एकं वाक्यं श्रुत्वा तस्मै किं भवति, संस्कारः भवति। अतः सा अन्ते गत्वा वक्तुं शक्नुवन्ति। एतदस्ति प्रक्रिया। तो वयम् एतस्याः प्रक्रियायाः यदि वयं व्यवहारं कुर्मः अस्माकं जीवने, तर्हि अस्माकं मुखे भाषा आगमिष्यन्ति। वयं यदि वदिष्यामः, अन्येपि चिन्तयित्वा वदति, एषः वदति अहमपि वदिष्यामि, कठिनं नास्ति, एषः यदि वक्तुं शक्नोति अहं किमर्थं वक्तुं न शक्नोमि, अतः वदिष्यन्ति। एतादृश वयं यदा व्यवहारं कुर्मः, तर्हि अखिलभारते किञ्चित् संस्कृतस्य संस्कारं भविष्यति। अनन्तरं गत्वा अखिलभारते पुनः संस्कृतस्य प्रचारं भवति, प्रसारं भवति, किं भवति, स्थापनं भविष्यति। वयं सर्वे संस्कृतेन वक्तुं शक्नुमः। एतस्य विषयस्य उपरि सर्वकारस्य किञ्चित् कर्तव्यमस्ति। ते यदि किमपि साहाय्यं न कुर्वन्ति तर्हि कठिनं भविष्यति। एतस्य विषये सर्वकारस्य अपि आवश्यकता अस्ति। अतः वयं किं करिष्यामः, पुनः यदा अत्र शिबिरं चलिष्यति तस्मिन् दिने भवन्तः सर्वेपि पुनः आगमिष्यति। अहं भवतां कृते प्रार्थनां करोमि। अहम् इदानीं मम वाक्यपुष्पाञ्जलिः श्रीगुरुदेवस्य चरणयोः समर्पयित्वा मम वाणीं विरामं ददामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। अस्तु, इदानीम् एकः नाटकः भविष्यति। अत्र अस्मिन् शिबिरे ये जनाः आसन् ते अत्र एकं नाटकं